नमः हिरण्याय च प्रपथ्याय च नमः किपुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तदे च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्याय च गेह्याय च नमः काट्याय च परेष्ठाय च नमो नय्याय च नवेश्याय च नमः पागुंधव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्व्याय च सूर्याय च नमः पर्याय च पन्नसत्याय च नमो पगुलमानाय च विघ्नते च नमः किदते च प्रक्षिदते च नमो वक्रिवेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो अजन्मकेभ्यो नमः निधतेभ्यो नमः देवकेभ्यः रुद्रापेन्द्रदस्पदे दरिद्रन्नीरनोधितान् येषां पुरुषाणाम् येषां पशूनां नाभेर्वाढोमो येषां किञ्चनाममतो यादे रुद्रस्य वादनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नो प्रजीवते इमागं रुद्राय तपसे कवर्धिने श्रीयद्वीराय प्रपदामहे पतिम् यथा नश्यमसद्यपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्झजोश्च मनराजते विलातस्यावरुद्रप्रणीतो मानो महान्तमुदमानो अर्भकं मानवक्षन्तमुदमानवक्षितम् मानो वदे पितरं मोदमातरं प्रियामानस्मन्वो रुद्ररीरिषः मानस्तोके तनये मानायुषमानो घोषमानो श्रीजुरीरिषः वीरान् मानो रुद्रभामितो वदीर्वैष्णन्तो नमसा विधेमते आराते गोघ्नबुधपूर्विष्णे क्षत्रीराय सुम्नस्मे देहस्तु रक्षाजनादिदेव प्रोजता जनः शर्म यच्छति वरः स्तुहि स्वतं कर्तरतं युवानं ब्रवन्नमेव भवत्नम